अद्यतन कक्षा शास्त्री प्रथम वर्गीयानां छात्राणां कृते आयोजिता वर्तते। ये छात्राः शास्त्री प्रथम वर्षे व्याकरण विषयं न आदाय साहित्यादि विषयम् आदाय पठन्ति। तेषां कृते अनिवार्य प्रथम पत्रं संस्कृत व्याकरणं वर्तते। तत्र लघु सिद्धांत कौमुदी इति पुस्तकं निर्धारितं वर्तते। तस्य पुस्तकस्य संधि प्रकरणं, समास प्रकरणं, कारक प्रकरणं च विशेषेण पठनीयं वर्तते। इदानीं अस्यां कक्षायां समास प्रकरणस्य सिद्धिः प्रक्रिया प्रचलति। एतत् क्रमे अद्य यथाशक्ति इत्यस्य प्रयोगस्य सिद्धिः करणीयः वर्तते। यथाशक्ति शब्दस्य सिद्धिः यथा भवति तथा मया निर्दिश्यते। अस्य प्रयोगस्य प्रथमं लौकिक विग्रहः, तदुपरांत अलौकिक विग्रहः क्रियते। इदानीम् अस्य प्रयोगस्य लौकिक विग्रहः वर्तते शक्तिम् अनतिक्रम्य। अलौकिक विग्रह शक्ति आम यथा इत्यवस्थायाम् अव्यम विभक्ति समीप समृद्धि इत्यादि सूत्रेण समास संज्ञा क्रियते। तदा कृतद्धि समासाश्च इत्यनेन प्रातिपदिक संज्ञा क्रियते। ततः परं सुपो धातु प्रातिपदिकयोः इत्यनेन सूत्रेण प्रातिपदिक घटक आम इत्यस्य विभक्तेः लोपः क्रियते। तदा भवति शक्ति यथा अस्याम् अवस्थायां प्रथमानिर्दिष्टं समासोपसर्जनम् इत्यनेन सूत्रेण यथा इत्यस्य उपसर्जन संज्ञा क्रियते। ततः उपसर्जनं पूर्वम् इत्यनेन सूत्रेण उपसर्जन संज्ञक यथा इत्यस्य पूर्व प्रयोगः क्रियते। तदा भवति यथा शक्ति। ततः पूर्व प्रातिपदिकत्वात् एक देश विकृत मनन्यवत् इति न्यायेन प्रथमा एक वचन विवक्षायां इंज्ञा प्रातिपदिकात् इत्यनेन सूत्रेण सुविभक्ति आनीयते। तदा भवति यथा शक्ति सु। ततः परम् अव्यादाप्सुपः इत्यनेन प्रथमम् अव्यय भावश्च इत्यनेन अव्यय संज्ञा क्रियते। पुनः अव्यय भावश्च इत अपर सूत्रेण नपुंसक संज्ञा अपि क्रियते। ततः अव्यादाप्सुपः इत्यनेन विभक्तेः लोपः प्राप्यते, किंतु लोपः क्रियते। तदा यथाशक्ति इत्यस्य प्रयोगस्य सिद्धिः भवति। अनेनैव प्रकारेण अग्रिमः प्रयोगः
सहरि इत्यस्य प्रयोगस्य सिद्धि यथा भवति तथा मया निर्दिश्यते। सहरि हरेः सादृश्यम्, हरेः सादृश्यम् इति लौकिक विग्रह। हरि अंगस सह इति अलौकिक विग्रह। इत्यवस्थायाम् अव्ययम् विभक्ति समीप समृद्धि इति सूत्रेण समास संज्ञा क्रियते। पुनः कृताधित समासाश्च इत्यनेन सूत्रेण प्रातिपदिक संज्ञा क्रियते। सुपो धातु प्रातिपदिकयोः इत्यनेन विभक्तेः लोपः क्रियते। तदा हरि सह इति भवति। इत्यवस्थायाम् अव्ययी भावे चा काले इत्यनेन सूत्रेण सह स्थाने स आदेशः क्रियते। तदा भवति हरि स। पुनः स इत्यस्य प्रथमानिर्दिष्टं समास उपसर्जनम् इत्यनेन सूत्रेण उपसर्जन संज्ञा क्रियते। उपसर्जनं पूर्वम् इत्यनेन सूत्रेण च पूर्व प्रयोगः क्रियते। तदा भवति सहरि। ततः पूर्व प्रातिपदिकत्वात् प्रथमा एक वचन विवक्षायाम् संज्ञा प्रातिपदिकात् इत्यनेन सूत्रेण सुविभक्ति आनीयते। तदा भवति सहरि सु। इत्यवस्थायाम् अव्यय भावश्च इत्यनेन सूत्रेण अव्यय संज्ञा क्रियते। पुनः अव्यय भावश्च इत्यनेन सूत्रेण नपुंसक संज्ञा क्रियते। ततः अव्यादाप्सुपः इत्यनेन सूत्रेण विभक्तेः लोपः भवति। तदा सहरि इत्यस्य प्रयोगस्य सिद्धिः भवति। अनेनैव प्रकारेण अग्रिमः प्रयोगः अनुज्येष्ठं वर्तते। ज्येष्ठस्य आनुपूर्वेण इति लौकिक विग्रहे ज्येष्ठ अंगस अनु इति अलौकिक विग्रहे अव्ययम् विभक्ति समीप इति सूत्रेण समास संज्ञा क्रियते। समासत्वात् कृतद्धित समासाश्च इत्यनेन प्रातिपदिक संज्ञा क्रियते। पुनः प्रातिपदिकत्वात् सुपो धातु प्रातिपदिकयोः इत्यनेन विभक्तेर्लोपः क्रियते। तदा भवति ज्येष्ठ अनु। इत्यवस्थायाम् अनु इत्यस्य प्रथमानिर्दिष्टं समासोपसर्जनम् इत्यनेन सूत्रेण उपसर्जन संज्ञा क्रियते। उपसर्जनं पूर्वम् इत्यनेन सूत्रेण च उपसर्जन संज्ञक अनु इत्यस्य पूर्व प्रयोगः क्रियते। तदा भवति अनुज्येष्ठ। ततः परं पूर्व प्रातिपदिकत्वात् प्रथमा एक वचन विवक्षायाम् ज्ञा प्रातिपदिकात् इत्यनेन सूत्रेण सुविभक्ति आनीयते। अनुज्येष्ठ सु इति। पुनः अनुज्येष्ठ इत्यस्य शब्दस्य अव्ययभावश्च इत्यनेन सूत्रेण नपुंसक संज्ञा भवति। अपर यत् सूत्रं वर्तते अव्ययभावश्च इत्यनेन सूत्रेण अव्ययभाव संज्ञा अपि क्रियते। ततः प्रथमा एक वचन विवक्षायां सुविभक्ति आनीयते। तदा भवति अनुज्येष्ठ सु। इत्यत्र सु इत्यस्य अव्यादाप्सुपः इत्यनेन लोपे प्राप्ते। किन्तु नाव्ययभावात् दतुमे पंचम्याः इति सूत्रेण
निषेधः क्रियते तथा च सु इत्यस्य स्थाने अमादेशः अपि क्रियते तदा अनुजेष्ठ अम इति भवति तदा अमि पूर्वः इत्यनेन सूत्रेण पूर्व प्रयोगे क्रियते अनुजेष्ठम इत्यस्य प्रयोगस्य सिद्धिः क्रियते अनेनैव प्रकारेण अग्रिमः प्रयोगः सचक्रम वर्तते चक्रेण जुगपत् इति लौकिक विग्रहे चक्रटा सह इति अलौकिक विग्रहे अव्ययम विभक्ति समीप समृद्धित इति सूत्रेण समासे कृते कृतद्धित समासाश्च इत्यनेन प्रातिपदिक संज्ञायां सुपो धातु प्रातिपदिकयोः इत्यनेन विभक्तेर्लोपः क्रियते तदा चक्र सह इति भवति अत्र सह इत्यस्य अव्ययभावे च काले इत्यनेन सूत्रेण स आदेशः क्रियते चक्र स इति भवति तदा प्रथमानिष्टं समास उपसर्जनम इत्यनेन सूत्रेण स इत्यस्य उपसर्जन संज्ञायाम् उपसर्जनम पूर्वम इत्यनेन सूत्रेण च पूर्व प्रयोगः क्रियते तदा भवति सचक्र पुनः पूर्व प्रातिपदिकत्वात् प्रथमा एक वचन विवक्षायां सुविभक्ति आनीयते तदा भवति सचक्र सु इत्यत्र अव्ययभावश्च इत्यनेन नपुंसक संज्ञायाम् अव्ययभावश्च इत्यनेन अव्यय संज्ञायाम् अव्ययत्वात् अव्यादाप्सुपः इत्यनेन पुनः सु इत्यस्य लोपे प्राप्ते तम प्रबाध्य नाव्ययभावाद् में पंचम्या इत्यनेन सूत्रेण निषेधः क्रियते तथा च सु इत्यस्य स्थाने अमादेशः अपि क्रियते तदा भवति सचक्र अम इत्यवस्थायाम् अमि पूर्वः इत्यनेन पूर्व रूपे कृते सचक्रम इत्यस्य प्रयोगस्य सिद्धिः यथा भवति तथा कृता मया पुनः अनेनैव प्रकारेण अग्रिम कक्षायां प्रयोगानां सिद्धिः भविष्यति इदानीं मया विरम्यते। ओ